सर्वेभ्यः राम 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 नमस्काराः स्वागतम्. Welcome to the 14th class of Learn to Chant the Yoga Sutras of Patanjali. So we've come a long way so far. Let's learn the remaining few sutras of the fourth pada, the Kaivalya pada, today. गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो योगेन चित्तस्य पदेन वाचाम् मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि. अथ चतुर्थः कैवल्यपादः. So we learned till the 17th sutra yesterday. तदुपरागापेक्षित्वात् चित्तस्य वस्तु ज्ञाता ज्ञातम्. We'll start with learning the 18th sutra today. Here the words are sada jnataha chittavrittayah sada jnatash chittavrittayah tat prabhoh purushasya aparinamitvat. Becomes tat prabhoh purushasya. Bha in Prabhu is a Mahaprana. Purushasya parinamitvat. Okay, let's learn this. Trai anuvadatu. Sada jnataश्चित्त vrittayah. सदा ज्ञाताश्चित्तवृत्तयः सदा ज्ञाताश्चित्तवृत्तयः तत्प्रभोः तत्प्रभोः पुरुषस्यापरिणामित्वात् पुरुषस्यापरिणामित्वात् सदा ज्ञाताश्चित्तवृत्तयस्तत्प्रभोः तदा ज्ञाताश्चित्तवृत्तयस्तत्प्रभोः सदा ज्ञाताश्चित्तवृत्तयस्तत्प्रभोः पुरुषस्यापरिणामित्वात् पुरुषस्यापरिणामित्वात् सदा ज्ञाताश्चित्तवृत्तयस्तत्प्रभोः पुरुषस्यापरिणामित्वात् तदा ज्ञाताश्चित्तवृत्तयस्तत्प्रभोः पुरुषस्यापरिणामित्वात् सदा ज्ञाताश्चित्तवृत्तयस्तत्प्रभोः पुरुषस्यापरिणामित्वात्. Coming to the 19th sutra. न तत् स्व आभासं न तत् स्वाभासं दृश्यत्वात्. Bha is a Mahaprana. When we tell it together, आभासं दृश्यत्वात्. न तत् स्वाभासं न तत् स्वाभासं न तत् स्वाभासं दृश्यत्वात् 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 न तत् स्वाभासं दृश्यत्वात् न तत् स्वाभासं दृश्यत्वात् न तत् स्वाभासं दृश्यत्वात्. Tamam. We'll go to the 20th sutra. Ekasamaye. There's no change when we join it. Ekasamaye. Cha ubhaya anavadharanam.
it becomes cha ubhaya becomes chobhaya, ubhayanavadharanam. एकसमये च एकसमये च एकसमये च उभयानवधारणम् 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 एकसमये चोभयानवधारणम् एकसमये चोभयानवधारणम् एकसमये चोभयानवधारणम् 21st सूत्र चित्त अंतर चित्तांतर दृश्ये बुद्धि बुद्धेः. So there are mahapranas there. बुद्धि बुद्धेः अतिप्रसंगः स्मृति संकरः च. बुद्धेः अति becomes बुद्धेरति. प्रसंगः स्मृति will be प्रसंग स्मृति. संकरः च becomes संकरश्च. चित्तान्तरदृश्ये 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 बुद्धिबुद्धेः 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 अतिप्रसंगः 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 स्मृतिसंकरश्च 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 चित्तान्तरदृश्ये बुद्धिबुद्धेः चित्तान्तरदृश्ये बुद्धिबुद्धेः चित्तान्तरदृश्ये बुद्धिबुद्धेः अतिप्रसंगस्मृतिसंकरश्च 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 चित्तान्तरदृश्ये बुद्धिबुद्धेरतिप्रसंगस्मृतिसंकरश्च चित्तान्तरदृश्ये बुद्धिबुद्धेरतिप्रसंगस्मृतिसंकरश्च चित्तान्तरदृश्ये बुद्धिबुद्धेरतिप्रसंगस्मृतिसंकरश्च 22nd sutra chitehe. So be very careful, there is no stress on that. It is not chitta, it is chitehe. Chiti अप्रतिसंक्रमायाः becomes चितेरप्रतिसंक्रमायाः तत् आकार आपत्तौ तदाकारापत्तौ स्वबुद्धि संवेदनम् स्वबुद्धि संवेदनम् चितेरप्रतिसंक्रमायाः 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 तदाकारापत्तौ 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 स्वबुद्धिसंवेदनम् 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 चितेरप्रतिसंक्रमायास्तदाकारापत्तौ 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 स्वबुद्धिसंवेदनम् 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 चितेरप्रतिसंक्रमायास्तदाकारापत्तौ स्वबुद्धिसंवेदनम्
चितेरप्रतिसङ्क्रमयास्तदाकारापत्तौ स्वबुद्धिसंवेदनम् चितेरप्रतिसङ्क्रमयास्तदाकारापत्तौ स्वबुद्धिसंवेदनम् उत्तमम् 23rd सूत्र द्रष्टृ दृश्य उपरक्तम् द्रष्टृदृश्योपरक्तम् चित्तं सर्व अर्थम् चित्तं सर्वार्थम् द्रष्टृदृश्योपरक्तम् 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 चित्तं सर्वार्थम् चित्तं सर्वार्थम् चित्तं सर्वार्थम्. So when we tell it together, uparaktam chittam becomes uparaktan chittam. Drashtridrishyoparaktan chittam sarvartham. द्रष्टृदृश्ययोपरक्तं चित्तं सर्वार्थम् द्रष्टृदृश्योपरक्तं चित्तं सर्वार्थम्. Okay. So it is just drishyoparaktam, drishya uparaktam, drishyoparaktam. We will go to the 24th sutra. Tat asankhyeya vasanabhihi. तदसंख्येयवासनाभिः चित्रम् अपि वासनाभिश्चित्रमपि परार्थं संहत्यकारित्वात्. So it becomes तदसंख्येयवासनाभिश्चित्रमपि परार्थं संहत्यकारित्वात्. तदसंख्येयवासनाभिः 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 चित्रमपि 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 परार्थं संहत्यकारित्वात्. परार्थं संहत्यकारित्वात् परार्थं संहत्यकारित्वात्. तदसंख्येयवासनाभिश्चित्रमपि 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 परार्थं संहत्यकारित्वात्. परार्थं संहत्यकारित्वात् परार्थं संहत्यकारित्वात्. तदसंख्येयवासनाभिश्चित्रमपि परार्थं संहत्यकारित्वात्. तदसंख्येयवासनाभिश्चित्रमपि परार्थं संहत्यकारित्वात् तदसंख्येयवासनाभिश्चित्रमपि परार्थं संहत्यकारित्वात्. उत्तमम् 25th sutra Vishesha. So pay attention to the sha and sha. Darshinaha Vishesha Darshinaha Atma Bhava Bhavana Vinivrittihi. So it is Atma Bhava Bhavana Vinivrittihi. विशेषदर्शिन आत्मभाव भावना विनिवृत्तिः. विशेषदर्शिनः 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 आत्मभाव भावना आत्मभावभावना आत्मभावभावना विनिवृत्तिः विनिवृत्तिः विनिवृत्तिः. विशेषदर्शिनः
विशेषदर्शिनः विशेषदर्शिनः आत्मभावभावनाविनिवृत्तिः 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 विशेषदर्शिन आत्मभावभावनाविनिवृत्तिः विशेषदर्शिन आत्मभावभावनाविनिवृत्तिः विशेषदर्शिन आत्मभावभावनाविनिवृत्तिः उत्तमम् 26 what happens at that time the sutra tells tada vivekanimnam kaivalya pragbharan chittam vivekanimnam m and na together nimnam kaivalya becomes nimnam kaivalya pragbharam bhakara is a mahaprana pragbharam chittam becomes pragbharan chittam. So let's learn this. Tada vivekanimnam तदा विवेकनिम्नं तदा विवेकनिम्नं कैवल्यप्राग्भारं चित्तम् कैवल्यप्राग्भारञ्चित्तं कैवल्यप्राग्भारञ्चित्तं तदा विवेकनिम्नं कैवल्यप्राग्भारं चित्तम् तदा विवेकनिम्नं कैवल्यप्राग्भारञ्चित्तं तदा विवेकनिम्नं कैवल्यप्राग्भारञ्चित्तम् उत्तमम् तत् छिद्रेषु प्रत्यय अन्तराणि संस्कारेभ्यः. So it becomes तच्छिद्रेषु प्रत्यय अंतराणि is प्रत्ययांतराणि संस्कारेभ्यः. तच्छिद्रेषु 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 प्रत्ययांतराणि प्रत्ययान्तराणि प्रत्ययान्तराणि संस्कारेभ्यः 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 तच्छिद्रेषु प्रत्ययांतराणि तच्छिद्रेषु प्रत्ययान्तराणि तच्छिद्रेषु प्रत्ययान्तराणि संस्कारेभ्यः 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 तच्छिद्रेषु प्रत्ययान्तराणि संस्कारेभ्यः तच्छिद्रेषु प्रत्ययान्तराणि संस्कारेभ्यः तच्छिद्रेषु प्रत्ययान्तराणि संस्कारेभ्यः 28 हानम् एषां क्लेशवत् उक्तम् हानमेषां क्लेशवदुक्तम् हानमेषां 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 क्लेशवदुक्तम् क्लेशवदुक्तं क्लेशवदुक्तम् हानमेषां क्लेशवदुक्तम् हानमेषां क्लेशवदुक्तं हानमेषां क्लेशवदुक्तम् The 29th sutra, the words are prasankhyaane api akusidasya becomes prasankhyanepyakusidasya sarvatha
Tha is a Mahaprana. Vivekakyatehe. So since it is k and ye together, there's a stress before that. Vivekakyatehe dharma meghah samadhihi. Dharma meghah samadhihi. Vivekakyatehe dharma becomes vivekakyater dharma meghah samadhihi. Let's learn this. Prasankhyanepi. प्रसङ्ख्यानेऽपि प्रसङ्ख्यानेऽपि Akusidasya. अकुसीदस्य Sarvatha vivekakyatehe. सर्वथा विवेकख्यातेः सर्वथा विवेकख्यातेः Dharma meghah samadhihi. धर्ममेघः समाधिः धर्ममेघः समाधिः प्रसङ्ख्यानेऽप्यकुसीदस्य सर्वथा विवेकख्यातेः. प्रसङ्ख्यानेऽप्यकुसीदस्य सर्वथा विवेकख्यातेः प्रसङ्ख्यानेऽप्यकुसीदस्य सर्वथा विवेकख्यातेः धर्ममेघः समाधिः. धर्ममेघः समाधिः धर्ममेघः समाधिः प्रसङ्ख्यानेऽप्यकुसीदस्य सर्वथा विवेकख्यातेर्धर्ममेघः समाधिः. प्रसङ्ख्यानेऽप्यकुसीदस्य सर्वथा विवेकख्यातेर्धर्ममेघः समाधिः प्रसङ्ख्यानेऽप्यकुसीदस्य सर्वथा विवेकख्यातेर्धर्ममेघः समाधिः So there's a smaller sutra finally. 30th sutra. Tatah klesha karma nivrittihi. So the only thing to remember here, tatah klesha karma nivrittihi. Tatah ततः ततः klesha karma nivrittihi. क्लेशकर्मनिवृत्तिः क्लेशकर्मनिवृत्तिः ततः klesha karma nivrittihi. ततः क्लेशकर्मनिवृत्तिः ततः क्लेशकर्मनिवृत्तिः Excellent. 31st sutra. Here the words are tada sarva avarana mala apetasya. Sarvavarana malapetasya ज्ञानस्य आनन्त्यात् ज्ञानस्यानन्त्यात् ज्ञेयम् अल्पम्. Anantyat ज्ञेयम्. So this word, the word we know ananta, then anantya. So from that anantyat ज्ञेयम् becomes anantyat ज्ञेयम्. So the ta becomes a jakara here. So let's learn this. Tada sarva varanamalapettasya. तदा सर्वावरणमलापेतस्य तदा सर्वावरणमलापेतस्य ज्ञानस्यानन्त्यात् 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 ज्ञेयमल्पम्. ज्ञेयमल्पम् ज्ञेयमल्पम् तदा सर्वावरणमलापेतस्य तदा सर्वावरणमलापेतस्य तदा सर्वावरणमलापेतस्य ज्ञानस्यानन्त्यात् ज्ञेयमल्पम्.
ज्ञानस्यानन्त्याज्ञेयमल्पम् ज्ञानस्यानन्त्याज्ञेयमल्पम् तदा सर्वावरणमलापेतस्य ज्ञानस्यानन्त्याज्ञेयमल्पम् तदा सर्वावरणमलापेतस्य ज्ञानस्यानन्त्याज्ञेयमल्पम् तदा सर्वावरणमलापेतस्य ज्ञानस्यानन्त्याज्ञेयमल्पम् Very good. 32nd Sutra. ततः कृतार्थानां this is ततः कृतार्थानां परिणाम क्रम समाप्तिः गुणानां समाप्तिर्गुणानां ततः कृतार्थानां ततः कृतार्थानां परिणामक्रमसमाप्तिः परिणामक्रमसमाप्तिः गुणानां गुणानां ततः कृतार्थानां ततः कृतार्थानां परिणामक्रमसमाप्तिर्गुणानां परिणामक्रमसमाप्तिर्गुणानां ततः कृतार्थानां परिणामक्रमसमाप्तिर्गुणानां ततः कृतार्थानां परिणामक्रमसमाप्तिर्गुणानां ततः कृतार्थानां परिणामक्रमसमाप्तिर्गुणानाम् 33rd सूत्र क्षणप्रतियोगी परिणामापरान्त निर्ग्राह्यः क्रमः निर्ग्राह्यः क्रमः so it is ni then r g and r again निर्ग्राह्यः क्रमः क्षणप्रतियोगी क्षणप्रतियोगी परिणामापरान्त परिणामापरान्त निर्ग्राह्यः क्रमः निर्ग्राह्यः क्रमः क्षणप्रतियोगी क्षणप्रतियोगी परिणामापरान्त निर्ग्राह्यः क्रमः परिणामापरान्तनिर्ग्राह्यः क्रमः परिणामापरान्तनिर्ग्राह्यः क्रमः क्षणप्रतियोगी परिणामापरान्त निर्ग्राह्यः क्रमः क्षणप्रतियोगी परिणामापरान्तनिर्ग्राह्यः क्रमः क्षणप्रतियोगी परिणामापरान्तनिर्ग्राह्यः क्रमः उत्तमम् 34th सूत्र पुरुष अर्थ शून्यानां पुरुषार्थ शून्यानां गुणानां प्रतिप्रसवः कैवल्यं becomes गुणानां प्रतिप्रसवः कैवल्यं स्वरूपप्रतिष्ठा वा चितिशक्तिः इति that becomes चितिशक्तिरिति पुरुषार्थशून्यानां
पुरुषार्थशून्यानां गुणानां गुणानां प्रतिप्रसवः कैवल्यम् प्रतिप्रसवः कैवल्यम् स्वरूपप्रतिष्ठा वा स्वरूपप्रतिष्ठा वा चितिशक्तिरिति चितिशक्तिरिति पुरुषार्थशून्यानां गुणानां प्रतिप्रसवः कैवल्यम् पुरुषार्थशून्यानां गुणानां प्रतिप्रसवः कैवल्यम् पुरुषार्थशून्यानां गुणानां प्रतिप्रसवः कैवल्यम् स्वरूपप्रतिष्ठा वा चितिशक्तिरिति स्वरूपप्रतिष्ठा वाचितिशक्तिरिति स्वरूपप्रतिष्ठा वाचितिशक्तिरिति पुरुषार्थशून्यानां गुणानां प्रतिप्रसवः कैवल्यम् स्वरूपप्रतिष्ठा वा चितिशक्तिरिति पुरुषार्थशून्यानां गुणानां प्रतिप्रसवः कैवल्यं स्वरूपप्रतिष्ठा वाचितिशक्तिरिति पुरुषार्थशून्यानां गुणानां प्रतिप्रसवः कैवल्यं स्वरूपप्रतिष्ठा वाचितिशक्तिरिति. And with that, we conclude the fourth pada. इति पातञ्जलयोगसूत्रेषु चतुर्थः कैवल्यपादः इति पातञ्जलयोगसूत्रेषु चतुर्थः कैवल्यपादः इति पातञ्जलयोगसूत्रेषु चतुर्थः कैवल्यपादः. उत्तमम् धन्यवादाः त्रयी. Done a great job by helping us all repeat all of the sutras very well. Dhanyavadaha. धन्यवादः. Okay, so there is one question. We'll just look at that and move on to practice for some time. So Ravish Mahodaya asks, when learning or practicing ourselves, is it advised to also chant the words individually without connecting before the complete chant of the sutra? Yes, that would be better because we would know where to take pauses in case we are not able to tell the entire sutra in one breath. So for example, Purushartha Pratyayanam, if Purushartha Shunyanam Gunanam, if we don't know where to stop, Purushartha Shunyanam Gunanam, if we do, that will be not acceptable. So that way, it would be better to split and then chant. Shashi Mahodaya asks, once learned fluently, how long it would take to recite full Yoga Sutras daily? On an average, it would take around 30 minutes. But depending on your speed, it would be less or more as well. In fact, we would be having a complete parayana of all the sutras of all the padas on 21st, which is International Yoga Day. So tomorrow during the class, there would be announcements pertaining to that. Otherwise, 6 to 7 a.m. on 21st July, we would be chanting the entire Yoga Sutras. So the links and the details will be sent out tomorrow. So you can always share it with everyone you know and anyone interested as well. So let us conclude today's class and then continue with the questions and practice. Those who wish to practice or have any questions can please stay back. Let's practice the fourth pada. Whoever wants to chant, please raise your hands. Rajesh Mahodaya.
राम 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 Ram. जन्मौषधि मंत्र तपस्समाधि या सिद्धयः उत्तमं महोदय, धन्यवादाः। मधुबाला भगिनी। हाँ भगिनि। जात्यान्तरपरिणामः प्रकृत्या पुरात् Very good. Initially, in the beginning, it is Jatyantara. There's no elongated vowel. Can you please try that again? जात्यन्तरपरिणामः प्रकृत्या पुरात्। Excellent. धन्यवादाः भगिनी। धन्यवादः। रवि महोदय। राम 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 भगिनी। राम राम राम। निमित्तमप्रयोजकं प्रकृतीनां वर्णाभेदस्तु ततः क्षेत्रिकवत्। Very well tried, Mahodaya. One small rule that we have is tatah. When there is a visarga followed by ksha, ततः we cannot do that. Tatah kshetrikavat would not be allowed as per the rules. Oh, So it has to be tatah and kshetrikavat. ततः क्षेत्रिकवत्. Yes. धन्यवादाः. धन्यवादः. पद्मावती भगिनी. नमस्ते भगिनी। राम राम। नमस्ते। राम। निर्माणचित्तान्यस्मिता मात्रात्। उत्तमं, धन्यवादाः भगिनी। धन्यवादः। चन्बकलक्ष्मी भगिनी। राम राम राम। प्रवृत्ति भेदे प्रयोजकं चित्तमेकमनेकेषाम्। उत्तमं भगिनी, धन्यवादाः। दीपा भगिनी। राम राम राम। तत्र ध्यानजमनाशयम्। तत्र ध्यानजमनाशयम्। परफेक्ट, धन्यवादाः। राधा भगिनी। कर्मा शुक्ला कृष्णं योगिनस्त्रिविधमितरेषां। कर्मा शुक्लकृष्णं योगिनस्त्रिविधमितरेषाम्। धन्यवादाः भगिनी। धन्यवादाः। पद्मा भगिनी। राम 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 राम। ततस्तद्विपाकानुगुणानामेवाभिव्यक्तिर्वासनानाम्। Excellent भगिनी, धन्यवादाः। तमम, you're chanting very well. All of you are chanting really well. Let's move to the next sutra. Janaki भगिनी। नमस्ते भगिनी, सुप्रभातम्। जातिदेशकालव्यवहितानामप्यानन्तर्यं स्मृतिसंस्कारयोरेकरूपत्वात्। उत्तमं, धन्यवादाः। धन्यवादः भाई। संतोष महोदय। जातिदेशकालव्यवहितानामप्यानन्तर्यं स्मृतिसंस्कारयोरेकरूपत्वात्। धन्यवादाः महोदय। धन्यवादः। रामचन्द्रन् महोदय। तसामनादित्वं चाशिषो नित्यत्वात्। तासामनादित्वं चाशिषो नित्यत्वात्। उत्तमं महोदय, धन्यवादाः। धन्यवादः भगिनी। So another option which we have is, if we are taking pauses after a couple of words, we can join how much ever we can. And then when we're taking a pause, we should follow
whatever is there in the purple version. So if we are telling tasam anaditvam cha and taking a pause here, then we cannot be telling shisho nityatvat. So that has to be tasam anaditvam cha ashisho nityatvat. Or if we are taking after cha shisho, then we have to tell tasam anaditvam cha shishah nityatvat. So that is where practicing with the split and trying to tell the entire sutra together helps us. So with that, let's continue. Dhanyavadaha Mahodaya. Pushpa Bhagini. नमो नमः. Namaste. हेतुफलाश्रयालम्बनैः सङ्गृहीतत्वादेशामभावे तदाभावः. Very good. Tadabhavaha in the last. Excellent. Uttamam Bhagini. Dhanyavadaha. Maya Bhagini. अधीते अधीतानागतं स्वरूपतोस्त्यद्भेदात्तर्माणाम् अधीतानागतं स्वरूपतोस्त्यद्भेदाधर्माणाम्. Uttamam Bhagini. Dhanyavadaha. Ujjwal Mahodaya. Am I audible? Yes, Mahodaya. Okay. ते व्यक्तसूक्ष्मगुणात्मनः. Uttamam. Dhanyavadaha. धन्यवादः. Jagannathan Mahodaya. नमस्कारः भगिनी. Namaste. परिणामैकत्वाद् वस्तुतत्वं Uttama. परिणामैकत्वाद् वस्तुतत्वं वस्तुतत्वं Vastutat. Correct. Dhanyavadaha. Vidyanandan Mahodaya. सुप्रभातम्. Suprabhatam. वस्तु साम्ये चित्तभेदात्योर्भक्तपान्थाः. Chitta Bhedat. Till here it was perfect. Tayor Vibhaktaf Panthaha. Do you want to try that again? वस्तु साम्ये चित्तभेदत्तयोर्विभक्तपन्थाः. Very good, Mahodaya. Dhanyavadaha. धन्यवादः. Suresh Mahodaya. नमस्ते महोदय. Namaste. ओके. न चैकचित्ततन्त्रं वस्तु तत्प्रमाणकं तदा किं स्यात्. Excellent. Uttamam Mahodaya. Dhanyavadaha. धन्यवादः महोदय. Julia Bhagini. Ram Ram Ram. Ram Ram. Taduparaga Chekti Varta Chittasya Vastunyata Anyatam. Okay. Do you want me to help you once? You want to repeat? Yes. Again? Yeah, I'll tell you, can repeat so that we are, yeah. Taduparagapekshitvat. Taduparagapekshitva. Chittasya. Vastu. Jnata Jnatam. Uttam. So I think if we practice, we will be able to tell it even better. Thank you. Yes. Dhanyavadaha Bhagini. So that was everyone who raised hands. Dhanyavadaha. It is an absolute pleasure listening to all of you chant daily. So let us conclude today's class. Sarve bhavantu sukhinah. Sarve santu niramayaha. Sarve bhadrani pashyantu. Ma kaschid dukkha bhag bhavet. Om Shanti Shanti Shanti. So Ram Ram Ram.
Dhanyavadaha. Thank you for joining us through this journey. There will be class tomorrow, so let us all join in at 6 a.m. So Dhanyavadaha.